विश्वादेव सवितर्दुरितानि करासु वा यद्भद्रं तम् आसु वा यस्य ज्ञानदया सिन्धोरगाधस्यानकः गुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च नमः परमात्मने। अस्माभिः गते पाठे यद्यत् पठितं तद् सकृत् स्मरामः। वयं तावत् अमरकोशस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य 58 पाठः नवपञ्चाशश्च श्लोकः गते पाठे गतपर्याये अस्माकं क्रमे सम्पन्नः। तत्र यमस्य अवशिष्टानि कानिचन नामानि कालो दण्डधरः श्राद्धदेवो वैवस्वतोऽन्तकः राक्षसः कौणपः क्रव्यादोऽस्रपाशरः इति तत्र इमानि नामानि पठितानि। इदानीं तावत् नवपञ्चाशस्य पाठस्य अथवा ऊनषष्टितमस्य पाठस्य अस्माकं क्रमे आरम्भः भवति। तत्र अग्रिमेण षष्टितमेन पद्येन राक्षसस्य अवशिष्टानि कानिचन नामानि पठनीयानि सन्ति। फलकं दर्शयितुकामः तिष्ठन्तु। रात्रिञ्चरो रात्रिचरः कर्वुरो निकषात्मजः यातु धानः पुण्यजनो नैऋतो यातु राक्षसी यातु रक्षसी इति। अत्र पश्यन्तु, रात्रौ चरति। चरधातुः द्वयोः अर्थयोः गत्यर्थे भक्षणार्थे च भवति। चरगतिभक्षणयोः। अतः रात्रौ यः चरणं करोति, हम्म, भक्षणं वा करोति, सः अपि राक्षसः भवति। अतः अस्माकं वैदिकपरम्परायां वैदिकशास्त्रानुसारं च रात्रौ भक्षणं न क्रियते। तत् सम्यक् न भवति। जैनिनस्तु सूर्यास्तात् परं न खादन्त्येव, तथा विवेकः। अस्तु, तर्हि रात्रौ भक्षणम् अथवा अन्यविधां या गतिं कुर्वन्ति ते राक्षसाः भवन्ति इति। आम्, तर्हि अत्र रात्रि इति उपपदे चरेष्टः इत्यनेन टप् प्रत्ययो भवति। चरा इति सिद्ध्यति खलु। प्रकृते रात्रेः कृते विभाषा इत्यनेन पाक्षिकः मुम् भवति, मुमागमः। अतः मुमः अनुस्वारः भवति। मुमागमपक्षे रात्रिञ्चरः, मुमागमाभावपक्षे रात्रिचरः इति तत्र श्लोके शब्दद्वयमस्ति खलु, रात्रिञ्चरः रात्रिचरः। अतः एतत् शब्दद्वयम् एवम् अत्र सिद्धं भवति मान्यः। ततः अग्रिमः शब्दः दृश्यते कर्वुरः इति। नमस्कारः महोदय, आम्, क्षम्यताम्। आम्। तत्र रात्रिञ्चरः, परन्तु तत्र रात्रिम् इति कथं भवति? तदेव मुमागमः इत्युक्तं खलु। ओ, अस्तु अस्तु। रात्रेः कृति विभाषा एवम्, अस्तु अस्तु, एतेन क्षम्यताम्। विकल्पेन मुमागमः। विकल्पेन, अस्तु, समीचीनम्। परसवर्णः न भवति वा तत्र? भवितुमर्हति। रात्रिञ्चरः भवति न रात्रिञ्चरः? विकल्पेन भवति वा पदान्तस्य। ओ एवम्, अस्तु।
तत्र पदान्तः अस्ति वा? आम्, मुम् आगम कृत्वा। रात्रौ चरति, रात्रौ इति सप्तम्यन्तं तत्। आम्, रात्रि ङि चर् ट प्रत्ययलक्षणेन समासे लुप्तः ङि तत्र आश्रीयते, अतः सुप्तिङन्तं पदमित्यनेन पदत्वं भवति। ओम्, पदान्तताम् अस्तु आश्रित्य मौनुस्वारः वा पदान्तस्य चैति तत्र अस्तु अस्तु। भवति, अतः उभयथा अपि भवति। सम्यक्। ततः अग्रे पश्यन्तु, अग्रिमं नाम वर्तते कर्वुरः। अत्र कथयति पश्यन्तु। कर्वुरः वर्णेन, अत्र पाठभेदं पश्यन्नस्मि। कुर्वुरः इति नास्ति, कर्वुरः इत्येव अस्ति। वर्णेन सह कर्वुरः अस्ति। कः राक्षसः? वर्णविशेषः स्यात् कश्चन। हम्म। यद्वा कर्वति नाम हिंसां करोति, हिनस्ति, कर्वहिंसायाम्। मद्गुरादयश्च इत्यनेन कुर्च् इति प्रत्ययः भवति, उणादिप्रत्ययः, तस्य उर इति अवशिष्यते। कर्व उर, कर्वुर, कर्वुरः इति हिंसां करोति। कश्चन वर्णविशेषः अपि अस्ति कर्वुरः वर्णेन इति अभिप्रायः स्यात् इति अहं चिन्तयामि। कः सः वर्णः इति तु द्रष्टव्यम्। कर्वुरं सलिले जलार्थे अपि भवति, हेम्नि सुवर्णार्थे अपि भवति, कर्वुरः पापरक्षसोः पापार्थे अपि भवति, राक्षसार्थे अपि भवति। कर्बुरा कृष्णवृन्तायां, कृष्णवृन्ता किमपि शाकं स्यात् वा औषधं स्यात् वा द्रष्टव्यम्। शबले पुनः अन्यवत् इति। शबलार्थे अपि एतद् भवति, पुनः अन्यवत्, अन्येन तुल्यम् इत्यर्थे अपि भवति इति कथयति। कः कोशः? मेदिनीकोशः। कर्बरः इति पाठान्तरम्। कर्बरः एवमपि पाठान्तरं दृश्यते कोशे। कुत्र दृश्यते? शब्दार्णवकोशे। नैरृतः कर्वरः, क्रव्यात् कर्बुरो यादु रक्षसि, अत्र कर्वरः इति पाठः अपि दृश्यते। कृहिंसायां तत् कर्वरः इति चेत् तर्हि कृहिंसायाम् इति धातोः कृ इत्यादि सूत्रद्वारा श्वरच् प्रत्ययः भवति। तस्य तर्हि वर इति अवशिष्यते, धातोः गुणः कर्बरा इति जायते इति अन्या अपि विरुक्तिः अत्र उक्ता। सम्यक्। अग्रिमः शब्दः अस्ति। महोदय, क्षम्यतां हा, महोदय, अत्र एकं पदं दत्तं महोदय, पुनः अन्यवत् इत्यस्य को अर्थः महोदय? तदेव सर्वं प्रायः इदानीं शब्दार्णवकोशस्य क्रमः अत्र द्रष्टव्यः इतोपि विस्तरेण अर्थज्ञानाय इति चिन्तयामि। अन्यवत् शब्दार्णवहनं मेदिनीकोशः। एतावता श्लोकेन तु अयमेव अर्थः लभ्यते। कर्बुरा कृष्णवृन्तायां, शबले नाम कृष्णवृन्तार्थे, शबले, पुनरर्थे, पुनः इत्यर्थे अपि स्यात् वा इति द्रष्टव्यम्। अन्यवत् नाम अन्येन तुल्यम् इत्यर्थे अपि कर्बुरः, कर्बुरा इति शब्दः स्यात् वा इति द्रष्टव्यम् इति ऊह्यते। इतोपि विशेषार्थज्ञानाय मेदिनीकोशे अत्र विद्यमानः क्रमः द्रष्टव्यः। कदाचित् गतश्लोकेन सह सम्बन्धः अथवा अग्रिमश्लोकेन सम्बन्धः स्यात् इति भवितुमर्हति। सम्यक्। अस्तु महोदय, पुनः पुनः कर्व इति धातुपाठे दर्पे इत्यर्थे कस्मिन् अर्थे? दर्पे, अत्र तु हिंसायाम् इत्यर्थे हा, धातूनाम् अनेकार्थत्वं भवति खलु। अन्यथार्थः। हम्म। अस्तु अस्तु, अपि च धन्यवादः। सर्वेपि धातुपाठः परिशीलनीयः। नाम एकत्रैव प्रसिद्धः धातवः तु सर्वत्र समानः, परन्तु एकत्र एव धातुः सर्वः कदाचित् तस्य अर्थनिर्णयः न। नाम क्षीरतरङ्गिणी, पुनश्च पाणिनिधातुपाठः तु अस्ति एव प्रसिद्धः, पुनश्च माधवीयधातुवृत्तिः प्रसिद्धः काचित् वर्तते, पुनश्च कल्पद्रुमकारादयः
अपि कोशकारः धातूनाम् अर्थान् कथयन्ति वाचस्पत्यपि अर्थाः उक्ताः वर्तन्ते तथापि यदि सः अर्थः न लभ्यते तर्हि धातूनाम् अनेकार्थाः इति सिद्धान्तः अस्ति निकषायाः आत्मजः निकषात्मजः तर्हि एषा निकषा का अस्ति काचित् राक्षसी स्यात् वा द्रष्टव्यं कल्पद्रुमम् एकवारं पश्यामः निकषा निकषा इति एकम् अव्ययं तु अस्ति एव निकटम् इत्यर्थे परन्तु राक्षसमाता सत्यं कल्पद्रुमे उक्तमस्ति काचित् राक्षसानां माता अस्ति तस्याः आत्मजाः एषः भवति राक्षसः अथवा एते राक्षसाः भवन्ति हम्म। मूर्धन्यः शः नाम निकषा इत्यत्र मूर्धन्यः षकारः वर्तते इति भावः सकारं नावगच्छन्तु निकषात्मजः इति निकषात्मजः इति अस्ति इति भावः अग्रिमः शब्दः यातुधानः तद्विषये किं कथ्यते यातूनि यातु नाम राक्षसः इत्येव रक्षांसि दधाति पुष्णाति स्वजातिपोषकत्वात् हम्म, नाम राक्षसानां पोषणं यः करोति सः अपि राक्षसः एव भवति इति भावः एवं खलु रा यातूनि रक्षांसि दधाति नाम पुष्णाति तेषां पोषणं करोति स्वजातिपोषकत्वात् नाम एते तु मम जातीयाः एव सन्ति मत्सदृशाः एव सन्ति मम आत्मीयाः सन्ति अतः सः अपि राक्षसः एव भवति इति महोदय यातुष यातु शब्दः कथं निष्पन्नः? स्यात् या धातुः तुन् प्रत्ययः कश्चन एवं वा? अस्तु। औणादिकः यातु यातुः या धातुः कमिमनिजनि गाभाया हिभ्यः इति सूत्रेण तु प्रत्ययः अस्ति तत्र औणादिषु दृश्यते अन्येपि तस्य अर्थाः सन्ति कालः वेग वायुः इत्यादयः राक्षसः इत्यपि अर्थः अस्ति परन्तु नपुंसकलिङ्गे एव राक्षसार्थः इत्यपि अत्र स्मर्यते धायः बहुलमन्यत्रापि इति युज् यातूनि यातु इति उपपदे धा धातोः युच् भवति युचः यू स्थाने योरनाको इत्यनेन अनादेशः भवति यातु धाना यातु धानः इति रूपं सिद्धं भवति इति भावः अन्यमपि उपायं कथयति कृत्तिलुडो बहुलमिति ल्युड्वा कृत्तिलुडो बहुलम् इत्यनेन ल्युट् अपि भवितुम् अर्हति कर्तृर्थे यद्यपि सः ल्युट् भावे भवति उत्सर्गतः कर्तृर्थे अपि सम्भवति बहुलम् इति ग्रहणसामर्थ्यात् यातूनि यातनाः यातु शब्दः यातनार्थे अपि भवन्ति धीयन्ते अस्मिन् वा इति ल्युट् नाम धीयन्ते नाम धार्यन्ते अस्मिन् नाम सः सर्वदा यातनाः स्वीकृत्य यातनाः धृत्वा अटन् भवति कस्य कृते कुत्र यातना दातव्या इति भावः अस्ति अत्र अतः एवं तत्र अर्थे अपि ल्युटि सति यातु धान यातु उपपदे धा धातोः ल्युट् प्रत्यये यातु धान इति शब्दः सिद्धः भवति अन्तस्थादिः नाम अत्र यकारः यः अस्ति सः अन्तस्थवर्णः अस्ति यरलवाः अन्तस्थाः इत्युच्यते खलु तद्भिन्नः अपि दृश्यते जातु धानः इत्यपि दृश्यते प्रयोगः जातु इति अव्ययं भवति कदाचित् इत्यर्थे जातु धानं नाम सन्निधानम् अस्य इति जातु धानः कदाचित् तस्य सन्निधानं भवति सन्निधानशब्देन किम् अत्र विवक्षितं स्यात् इति द्रष्टव्यम् धानमेतस्य सन्निधान इति अर्थः उच्यमानः अस्ति खलु सन्निधानं तु निकटम् इत्यपि अर्थः भवति आरम्भः इत्यपि अर्थः भवति आरम्भः इत्यपि अर्थः अस्ति नाम कदाचिदेव आरम्भः अस्ति तस्य भक्तेः वा ईश्वर आराधनस्य वा यथा रावणः आसीत् कदाचिदेव शङ्करं सः शङ्करस्य उपासनां कृतवान् सर्वदा न क्रियते अथवा किमपि कार्यं कदाचिदेव सः आरभते सर्वदा न आरभते इति भावः एवमपि
जातुधानाः इति रूपेण अपि तत्र व्युत्पत्तिः दृश्यते। हम्म। महोदय, धीयन्ते इति हम्म। नकारः किमर्थं? धाना इति। ल्युटि ल्युट् ल्युटि ल्युट् जातः। धीयन्ते इत्यत्र धा धातुः अस्ति। धा धातु तर्हि। उपपदसमासः अत्रापि। हाँ, उपपदसमासे पूर्वमपि पठितम्। अम्बुधि, अम्बुधौ, अम्बुधः। तत्र तु ध इति एव आयाति, धान इति न भवति खलु। तत्र तत्रापि भिन्नः धीयन्ते। प्रत्ययः स्यात्, क प्रत्ययः स्यात्। तत्र तु ल्युट् प्रत्ययः अस्ति। ल्युटः यु स्थाने अनादेशः भवति इति भेदः। अन् इति आदेशः। अस्तु अस्तु आम्, योरनाकौ इति। अस्तु महोदय। तथा पश्यन्तु, विचित्रं नाम एकमस्ति राक्षसस्य, पुण्यजनः। आहा। तर्हि एतत्तु पुण्यश्चास् एतत् विपरीततया वक्तुं तदेव तदेव शक्नुमः। पुण्यश्चासौ जनश्च, तदेव उक्तं विरुद्धलक्षणया। पुण्यश्चासौ जनश्च विरुद्धलक्षणं नाम लक्षणायाः कश्चन भेदः अस्ति। विरुद्धलक्षणं नाम यं शब्दं वयं वदामः साक्षात् तस्य विपरीतार्थः तत्र गृह्यते, अथवा विपरीतार्थः विवक्षितः भवति। तर्हि सा पुण्यं तु किमपि नास्ति तस्य, नाम पुण्यात् सर्वं विपरीतमेव करोति, तादृशः दुष्टः सः। अपि च एवमेव अन्यः अपि एकः प्रयोगः श्रूयते तत्र अलुक् प्रकरणे। देवानां प्रियः इति। देवानां प्रियः इति श्रोतुं तु बहु सम्यक् भासते, परन्तु देवानां प्रियः इत्यस्य अर्थः भवति मूर्खः इति। तर्हि कदाचित् अ, कथं कस्यचित् मूर्खः भवति महोदय देवानां तदेव विषये? सा विरुद्धलक्षणा एव अस्ति तत्र। एवं वा? अस्तु। परन्तु प्रसिद्धः प्रयोगः अस्ति मूर्खार्थे। भवन्तस्तु देवानां प्रियाः मन्यः। संस्कृते यदि गाली दातव्यमस्ति तर्हि एव- एव। संस्कृतस्य गालिः अपि तथा कथं मृदुशब्दैः युक्ता भवति पुरतः यदि संस्कृतज्ञानं न वहति तर्हि स तु अन्तः अन्तः एव प्रसन्नताम् अनुभवति। ओहो, अहं तु देवानां प्रियः अस्मि, आहा। परन्तु तस्य अर्थः भवति मूर्खः इति। एवमेव भवान् तु पुण्यजनः, देवानां प्रियः। तर्हि अरे अहं तु पुण्यजनः अस्मि। तत्र विरुद्धलक्षणं यदि विरुद्धलक्षणार्थः नास्ति तर्हि कदाचित् सज्जनः अपि पुण्यजनः भवितुमर्हति, राक्षस एव इति नास्ति। अथ पुण्यजनो यक्षे राक्षसे सज्जनेऽपि सज्जनेऽपि पश्यन्तु इत्यपि अस्ति। सम्यक्। इति विश्वकोशे उक्तम् अस्ति। ततः नैरृतः इत्यस्ति। निर्ऋतेः अपत्यम्। अस्य माता काचित् निर्ऋतिः अपि अस्ति, तस्य अपत्यम्। तर्हि तस्य अपत्यमित्यनेन अणि सति नैरृतः इति सिद्धं भवति, आदिवृद्ध्यादिकं कृत्वा यस्य इति च इत्यादिकं च कृत्वा। यातु रक्षसी, यातुः भवति पृच्छति स्म खलु, यातुः इत्यत्र कथं भवति इति तत् पश्यतु। यातु रक्षसि, यातु च रक्षश्च, यातु रक्षसी। अत्र पश्यतु, अत्र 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 इतरेतरयोगद्वन्द्वः अस्ति। इतरेतरयोगद्वन्द्वे नपुंसकलिङ्गे द्विवचनस्य द्वितीय प्रथमविभक्ते द्विवचनम् अस्ति। मनः मनसि मनांसि इति यथा भवति, अतः अत्र इतरेतरयोगद्वन्द्वे नपुंसकलिङ्गप्रयोगेण इदं ध्वनितं यत् प्रकृते यातु शब्दः अपि नपुंसकलिङ्गे, रक्षस शब्दः अपि नपुंसकलिङ्गे भवति इति भावः। तर्हि तत्र कमि मनि जनि इत्यादि सूत्रद्वारा तु प्रत्ययो भवति, यात् इति शब्दः सिद्धः भवति। अर्धर्चादिगणीयः अस्ति एतत्। किं कः अभिप्रायः अर्धर्चादिगण्यः इति चेत्, अर्धर्चादिगणे पठितः शब्दः उभयलिङ्गिनः भवन्ति, पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। यथा अर्धम् अर्धः, सूत्रं सूत्रः। परन्तु सूत्रं पठामः खलु वयम् अष्टाध्याय्यां, तत् सूत्रः पुल्लिङ्गे अपि अस्ति। तथापि प्रसिद्धः व्यवहारः नपुंसके एव अस्ति, सूत्रम् इति। एवं यातु शब्दः अर्धर्चादिगणपाठकारणात्, सूत्रकारेण अर्धर्चादिगणे पठितः इति कारणतः पुल्लिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति इति भावः। रक्षसि, रक्षसशब्दः, रक्षन्ति अस्मात्। यस्मात् रक्षन्ति के, देवाः वा ईश्वराः वा इत्यर्थे असुन् भवति। तत् रक्षधातोः असुन् प्रत्यये रक्षस् शब्दः सिद्धः भवति, नपुंसकलिङ्गे एषः भवति। भीमादयोपादाने एवमपि अस्ति, नाम तत्र
भीमादिगणे ये शब्दाः पठिताः सन्ति ते अपादानार्थे निपात्यन्ते इत्यपि अस्ति। अतः प्रकृते अपादानार्थः अस्ति, नाम यस्मात् रक्षन्ति केऽपि अन्य रक्षाम् अन्ये केऽपि कुर्वन्ति, परन्तु यस्मात् तत्र नाम तत्र प्रत्ययः यः असुन् अस्ति सः अपादानार्थकः अस्ति इति भावः। अतः एषः रक्षः भवति इति। वदन्तु मान्यः, कश्चन प्रश्नः अस्ति वा? स्पष्टं? महोदय, तमिळ्नाड् हा, अपि च केरला हा, अपि च कर्णाटका हम्म, एतेषां एका ट्रैब् ट्रैब् इति संस्कृते कथं वक्तव्यम्? समूहः वा समूहः, एकः समूहः, बहु पुराणः समूहः, हा, कुरुम्बा इति नामधेयं हा। तेषाम्। अत्र ते वने वसन्ति। तमिळ्नाडु कर्णाटके केरळे च इति वा? आम्, अस्तु, वदतु। हा, अग्रे। तत्र कुरुम्बा इति तेषां नामधेयमस्ति। अत्र राक्षसानामपि नाम अस्ति खलु, कुर्वर, कर्वुर्। ततः कुर्वर न, परन्तु ते राक्षसाः न, परन्तु वने जीवन्ति। जीवन्ति चेत् तर्हि साम्यं कथं न कर्तुं शक्नुमः? ततः कुरुम्बा आगतं इति वा? कर्णाटके अपि सन्ति। कर्णाटके एकः समुदायः अस्ति लिङ्गायताः इति। न, तद्भिन्नं। न न न, तद् वदामि। तत् समीपस्थाः कुरुम्बाजनाः तत्र भवन्ति इति मया श्रुतमस्ति। यतः कर्णाटकं गच्छन् भवामि मम। एतेषां लिङ्गायत् कम्युनिटि इति किमपि नास्ति, शेड्यूल् ट्रैब् इति एव। तथा तथा। भाषा अपि भिन्ना। वीरप्पनः तस्य समुदायस्य एव तु नासीत् खलु? न न न दुष्टः वीरप्पनः ब्राह्मणः आसीत्, पश्यन्तु। न न नास्ति वा? नाम जन्मनः इति श्रुतं मया। अग्रे तु राक्षसः सम्पन्नः। अस्तु। कुरुबरः, महोदय, आम्। अ, अत्र अर्धर्चादि इति हाँ, यः हाँ। गण अस्ति तत्र साक्षात् तु यातु न दत्ता, किन्तु तत्र तद् तत्र भूतपिशाचे भूतपिशाचे इत्यर्थे लिङ्गद्वयं हा, तद् अथवा स्वीकर्तुं शक्नुमः। तद् आकृतिगणः अपि स्यात् सः। अस्तु। क्वचित् पुल्लिङ्गे अपि एषः व्याख्याता रूपं दृष्टवान् स्यात्, नो राक्षसः। चेत् नो चेत् महोदय, यातु भूतपिशाचे इत्यर्थे स्वीकृत्य हम्म। लिङ्गद्वयं कर्तुं शक्नुमः। तदेव, नाम राक्षसार्थे लिङ्गद्वयं कथयन् अस्ति एषः। कदाचित् एवं भवति, लिङ्गपरिवर्तनकारणात् अर्थपरिवर्तनं भवति। परन्तु पुल्लिङ्गे तु अन्य अर्थाः दृश्यन्ते। यदि वयं कोशान्तरं पश्यामः, नपुंसकलिङ्गे अपि तत्र राक्षसार्थे अपि लिङ्गद्वयं भवति इति एषः कथयन् अस्ति अत्र इति चिन्तयामि अहम्, अर्धर्चादि। यतः पुल्लिङ्गे यदि भिन्नार्थः अस्ति तर्हि तद्विषयस्यापि एतेन निर्देशः करणीयः खलु, परन्तु न कृतः। अतः अर्धर्चादिगणः अस्य मते, कस्य मते? व्याख्यातुः मते आकृतिगणः भवितुमर्हति इति समन्वयनं करणीयं तावदेव। अस्तु। यातु रक्षसि इति अन्तिमं यत् पदमस्ति अत्र नपुंसक लिङ्गे प्रदर्शितः। आम् आम्, यातु च रक्षश्च, यातु रक्षसि इति अस्तु चेत्। महोदय, पुनः भीम आदेव अपादाने इति भीमादिगणे सूत्रे पठिताः शब्दाः अपादानार्थकाः निपात्यन्ते इति तस्य अर्थः इति चिन्तयामि। तत्रापि महोदय रक्षस इति साक्षात् न दत्ता, तत्रापि तदेव समानरीत्या आकृतिगणाः भवन्ति। आकृतिगण महोदय, यत्र यत्र सर्वत्र आकृतिगण न लिखितं, किन्तु लक्षण अनुरोधेन वयं हा, स्वीकर्तुं शक्नुमः। लक्ष्यानुरोधेन स्वीक्रियते, सर्वत्र न दृश्यते चेदपि। केचन प्रसिद्धाः गणाः तु निश्चितसङ्ख्याकाः एव भवन्ति, यथा सर्वादिगणः। तत्र तावन्त एव
पञ्चत्रिंशदेव, ततोपि अधिकाः न। अन्यत्र रक्ष्यानुरोधेन अन्तर्भावः भवति, बहुत्र क्रियते। अस्तु महोदय, गतवर्गे एकः तत्र प्रश्नः अस्ति, कोणप् इति सिद्धे अर्थं तत्र अण् इति साक्षात् प्रत्यय न दत्तः, किन्तु वयं न इति प्रत्ययं स्वीकृत्य तस्य सिद्धिः कृता। हा। तत्र महोदय एकः वार्तिका अस्ति, अ, अ, ताच्छीलिके ने अकृतानि भवन्ति। ताच्छीलिके तत्र अणेऽपि अणकृतानि भवन्ति। हा, तर्हि वदतु। तत्र तत्र महोदय अण् इति अ, यत् कार्यम् अस्ति तत् कार्यं न प्रत्ययं प्रत्ययः अपि कर्तुं योजयित्वा अपि शक्नोति। अ, शक्नोति। तदर्थं महोदय अत्र अण् इति दत्तः। इत्युक्ते शीलमिति अण् इति उक्तम्। कोणप इति अकारान्त अस्ति, उत्सर्गतः अत्र अजाद्यतश्टाप् इति सूत्रेण हम्म। टाप् इति प्रत्ययः भवेत्, किन्तु अण् इति योजित्वा तत् टिड्ढण् इति सूत्रेण नि प्रत्ययः अस्ति, अतः कोणपि इति स्यात्। तदर्थं महोदय एवं दत्तम्। भवितुमर्हति, ताच्छीलिके अणेऽपि अणकृतानि भवन्ति इत्यनेन तर्हि भवितुमर्हति, शीलार्थकः अण् तद्वार्तिकमादाय एव भवितुमर्हति। तस्य उल्लेखः न कृतः अत्र, अतः तथा अस्ति। परन्तु भवतु, तथा समन्वयनं करणीयं व्याख्यातुः चेत् शीलम् इत्यण इति यदुक्तं तस्य समन्वयनं भवितुमर्हति, नास्ति क्लेशः। अस्तु, एकः महोदय अत्र अत्रैव फलके दृश्यते प्रथमं शब्दं राक्षस, तत्र अन्तिमं पङ्क्ति अस्ति महोदय, राक्षस यातुधाने स्यात् चण्डायां राक्षसी स्मृता। कुत्र अस्ति? अत्र प्रथमं शब्द यः अस्ति राक्षसः, तत्र अत्रैव महोदय, अत्रैव अस्मिन्नेव श्लोके। हा। आम्, अत्र अन्तिमं पङ्क्तिः अस्ति महोदय, राक्षसौ यातुधाने, इत्युक्ते राक्षस यातुधाने इत्यर्थे स्यात् चण्डायां राक्षसी स्मृता। अस्य को अर्थः महोदय? कुत्र अस्ति, मां दर्शयतु। महोदय राक्षस इति यः प्रथम फलके वदतु, फलके कुत्र अस्ति? फलके महोदय अत्र अधः अन्तिमं पङ्क्ति महोदय, कोणप् इति प्राक् अत्रैव अस्ति महोदय। राक्षस, राक्षसः यातुधाने आम् आम् आम्, स्यात् अस्य पङ्क्ति चण्डायां राक्षसी स्मृता। यातुधानार्थे राक्षसशब्दः भवति, चण्डार्थे राक्षसी इति शब्दः भवति, तावदेव। अस्ति। अत्र अस्य प्रक्षिप्तश्लोकस्य स्थापनाय किमर्थं महोदय? प्रक्षिप्तः वा? एकक्षणं, तत्र अन्या व्याख्या अस्ति खलु। मेदिनीकोशस्य अस्ति एषः श्लोकः, मेदिनीकोशस्य उदाहरणं दत्तमस्ति, तावत्। व्याख्याता क्वचित् अन्यस्य कोशस्यापि श्लोकानानि ददाति, मेदिनीकोशस्य अस्ति। धन्यवादः। पर्यायशब्दस्य कथनाय तावत्। अस्तु अस्तु। हा, तर्हि मङ्गलं कुर्मः अधुना। यातूनि इत्यस्य को अर्थः महोदय? राक्षसाः न, बहुवचनं। यातूनि रक्षांसि इत्यत्र यातूनि यातूनि यातूनि। अर्थः राक्षसः इति एव। यातु राक्षसः, यातुनि द्वौ राक्षसौ, यातूनि आ, बहवः राक्षसाः। अस्तु अस्तु। एवं रक्षः रक्षसी रक्षांसि। शब्दः नपुंसकलिङ्गे, बोधः राक्षसस्य। यथा मित्रं, हा, सीता रमायाः मित्रम् अस्ति, तद्वत्। केचन अस्तु। शब्दाः नित्यलिङ्गिनः भवन्ति। सम्यक्। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य
नवपञ्चाशः षष्टितमश्च श्लोकः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयम् आदाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः। श्रोतृभ्यः भवद्भ्यः शुभदिनं। नमो नमः।